अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य ओडिशा राज्यस्य 3 दिवसीय यात्रायां भवेत्। सांसदैः विधायकैः अथ पदाधिकारिभिः समं मेलनं कुर्यात्। एकां जनसभामपि सम्बोधयेत् असौ। लोकसभायाम् अद्य महत्वपूर्णं विधेयकद्वयम् उपस्थापितं स्यात्। सदनद्वये अपि प्राइवेट मेंबर बिजनेस इति काले अनेकानि निजविधेयकानि अपि उपस्थितानि भवेयुः। महाराष्ट्रे मुख्यमन्त्रिणः नाम आलक्ष्य भवेत् स्थितिः स्पष्टा इति अनुमीयते। अमितशाहस्य गृहे गतरात्रौ मन्त्रणा समाचरिता। महायुतिदलस्य नेतृत्रयमपि सम्मिलितम् अभवत्। संभल स्थितस्य मस्जिद इत्येतस्य सर्वेक्षणप्रकरणम् आलक्ष्य अद्य उच्चतमन्यायालये वादश्रवणं मस्जिद समितिना अवर न्यायालयस्य आदेशाय उच्चतमन्यायालये कृतं समाह्वानम्। विश्व चतुरंग प्रतियोगितायां गुकेश लिरेनयोः मिथः अद्य क्रीडिष्यते। चतुर्थचरणस्य स्पर्धा। 3 चरणेषु स्थितिः समाना एव। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य आरभ्य ओडिशा राज्यस्य 3 दिवसीय यात्रायां गच्छेत्। ओडिशा राज्ये अद्य सायं भाजपा इति दलस्य राज्यीय मुख्यालये प्रधानमन्त्री नरेन्द्र मोदी सांसदैः विधायकैः अन्यैः अधिकारिभिश्च साकम् उपवेशनं कुर्यात्। अद्य प्रधानमन्त्री तत्र एकां जनसभामपि सम्बोधयेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः तमिलनाडु राज्यस्य 4 दिवसीय यात्राक्रमे अद्य नीलगिरि जनपदस्य उद्गममण्डलं गच्छेत्। एतस्मिन् अवधौ राष्ट्रपतिः उद्गममण्डलं स्थिते राजभवने आदिवासी महिला स्वयं सहायता समूहानां सदस्यैः अथ नीलगिरि जनपदस्य आदिवासी समुदायानां प्रमुखसदस्यैः सह संवादं कुर्यात्। संसदः शीतकालीनं सत्रं प्रवर्तमानमस्ति। अद्य तावत् संसदः शीतकालीनसत्रे लोकसभायां महत्वपूर्णं विधेयकद्वयं सदने प्रस्तोष्यते। वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या ऐषमः वित्तालयसम्बद्ध विधिसंशोधनविधेयकं सदने प्रस्तुयात्। लोकसभायां तावत् रेलमन्त्री अश्विनी वैष्णवः ऐषमः रेलसंशोधनविधेयकं सदने पारितं कर्तुं प्रस्तुयात्। महाराष्ट्रस्य मुख्यमन्त्रिपदाय दिल्ल्यां केन्द्रीय गृहमन्त्रिणः अमितशाहस्य गृहे एकं महत्वपूर्णोपवेशनम् अभवत्। गते रात्रौ समाचरिते उपवेशने महायुतिदलस्य देवेन्द्रः फडणवीसः, एकनाथः शिन्देः, अजितपवारः च 3 अपि नेतारः उपवेशने उपस्थिताः अभवन्। एतदतिरिक्तं भाजपा इति दलस्य राष्ट्रियाध्यक्षः JP नड्डा उपवेशने उपस्थितः आसीत्। एतदुपवेशनं प्रायः घण्टाद्वयं यावत् प्रचलितम्। एकदिवसपूर्वं भाजपा इति दलस्य राष्ट्रिय महासचिवः विनोदः तावडेः अमितशाहस्य गृहे एव मिलितवान् आसीत्। कलकत्ता विश्वविद्यालये संस्कृतविभागद्वारा नवम्बर मासस्य 27 दिनाङ्के संस्कृतविश्वसम्मानकार्यक्रमः आयोजितं गतः। वेदान्तस्य अथ भारतीयज्ञानपरम्परायाः सततप्रासङ्गिकता विषये केन्द्रिते एतस्मिन् ज्ञानवर्धके कार्यक्रमे पद्मविभूषणः डॉक्टर कर्णसिंहः वर्तमानसमये वेदान्तस्य प्रासङ्गिकता विषये स्वीयं विचारं प्रकटितवान्। अथ विज्ञान साहित्य राजनीति कला सामाजिक परिष्कार आध्यात्मिकता क्षेत्रेषु च बंगालस्य असाधारणं योगदानं प्रशंसितवान्।
कुर्वन्नेभिः कर्माणि जिजीविषेशतं सुमाः एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे. ईशावास्य उपनिषद, the first line is Jnana Yoga. ईशावास्यमिदं सर्वं यत्किञ्चित्यां जगत् तेन त्यक्तेन भुञ्जीथा मा विधिकस्य सुद्धरम्. But people forget the second line. कुर्वन्नेभिः कर्माणि जिजीविषेशतं समाः एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे. You've got to work here. Yoga just doesn't mean sitting back and waiting for the divine to come. You've got to work. You've got to do something for society. You've got to serve. That is the Karma Yoga. भारतीय ज्ञान परंपरायां पुनरुद्धार प्रसारे पद्म विभूषणस्य डॉक्टर कर्णसिंहस्य अभूतपूर्वं योगदानम् अवलम्ब्य कुलपतिपदासीना प्रोफेसर संता दत्ता डे इत्येषा डॉक्टर कर्णसिंहाय ऐषमः वैश्विक संस्कृत पद्म प्रभा सम्मानं प्रदत्तवती. कार्यक्रमे केनोपनिषदि आधारितस्य केनोपनिषद ब्रह्म की शक्ति इत्येतस्य पुस्तकस्य विमोचनमपि सञ्जातम्. मोतीलाल बनारसीदास प्रकाशन द्वारा प्रकाशिते एतस्मिन् महत्वपूर्णे ग्रन्थे 6 प्राचीन हस्तलिपीनां भाष्य भाष्य टिप्पणी दीपिकादीनां लिखिताः संस्कृतटीकाः सम्मिलिताः सन्ति. एतस्मिन् पुस्तके डॉक्टर कर्णसिंह द्वारा लिखिताः आङ्ग्लटीकाः अथ कलकत्ता विश्वविद्यालयस्य संस्कृत विभागाध्यक्षेण डॉक्टर कमल कुमार मिश्र द्वारा लिखितः हिन्द्यानुवादः अपि सम्मिलितः अस्ति. The unity of all religions, the fact that the human race is a family and that we have to work for the welfare of everybody. These are the messages of the Upanishads. It's not easy. The young people, I'd like to say, it's not easy. There are lots of problems you'll face, but you've got to face those problems, basically. And I'm going to end with a shloka from the Kathopanishad, which Swami Vivekananda used to like very much. And that is a shloka that exhorts us to awake and arise and walk across a razor-edged path until we reach our goal. The path is not easy. Uttishtata, jagrata, prapya varan nibodhata, shurasya dhara nishita duratya, durgam pathasat tavayoga. तावत् स्वीये संबोधने कलकत्ता विश्वविद्यालयस्य कुलपतिपदासीना प्रोफेसर सांता दत्ता डे इत्येषा महत्वपूर्णेषु विषयेषु निजविचारं प्रकटितवती. The National Education Policy, NEP 2020, emphasizes reconnecting with our rich cultural heritage and values. In this context, the study of the Upanishads is particularly significant, offering profound insights into life and spirituality. The Sanskrit Department of University of Calcutta is actively working to revive the essence of Sanskrit and India's studies. अत्र कार्यक्रमे मुख्यातिथित्वेन प्रसिद्धा नृत्यांगना पद्मश्री शोभना नारायणः, विश्वविद्यालयस्य कुलसचिवः प्रोफेसर देवाशीष दासः, विद्यार्थिनः अथ अन्ये अपि गणमान्याः जनाः उपस्थिताः आसन्. झारखंड राज्यस्य मुख्यमन्त्रित्वेन शपथग्रहणानन्तरं हेमंत सोरेन इत्येषः राज्ये नियुक्तिप्रक्रियायां तीव्रताविषये चर्चां कृतवान्. झारखंड मुक्ति मोर्चा इति दलस्य कार्यकार्यध्यक्षः हेमंत सोरेन इत्येषः ह्यः झारखंड राज्यस्य 14 मुख्यमन्त्रित्वेन शपथं स्वीकृतवान्. शपथग्रहणसमारोहस्य आयोजनं रांचीनगरस्य ऐतिहासिके मोरहाबादी प्राङ्गणे जातम्, यत्र राज्यपालः संतोष गंगवारः तस्मै पदस्य गोपनीयतायाः च शपथं प्रतिज्ञापितवान्. हेमंत सोरेनः एकाकी एव शपथं स्वीकृतवान्. शीर्ष न्यायालये अद्य संभल स्थितस्य शाही जामा मस्जिद इत्येतस्य सर्वेक्षणादेशं विरुध्य कृतायां याचिकायां वादश्रवणं भवेत्. एतस्यां याचिकायां मस्जिद समित्या अवर न्यायालयस्य आदेशं विरुध्य उच्चतम न्यायालये समाह्वानं कृतम्.
स्वयाचिकायां याचिकाकर्ता अवदत् यत् सर्वेक्षणं शीघ्रतायां जातं येन क्षेत्रस्थितिः असामान्या जाता इति। मुख्यन्यायाधीशस्य संजीव खन्ना इत्येतस्य अथ न्यायमूर्तेः संजय कुमारस्य पीठम् एतत् वादश्रवणं कुर्यात्। सिंगापुरे क्रीड्यमानायां विश्व चतुरंग प्रतियोगितायां भारतस्य गुकेशः चाइनादेशस्य च लिरेन् इत्येतयोः मध्ये अद्य चतुर्थचरणस्य स्पर्धा भवेत्। अवधेयं यत् अधुना यावत् त्रिषु चरणेषु उभयोः स्थितिः समाना एव अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।